नहीं परमात्मा से श्री स्वाहा मधुमत्र महाशिकार विषड़ा आना हमें कहा करना कहूँ चाहूँ नेतृत्व रहा विषड़ा नेतृत्व कर शरीष कारण नेतृत्व करता दुर्गुण तब माया आज राय बड़ा वो रोचितिक वंदा हाँ ज्यादा त्रसम सबूतों साधना सुरक्षा सांदर्भ बातों सबूतों में त्रिशंकर प्रावधान तो चला क Surya Kori What? Well. No! Oh. 电话没响。 哈哈。<laughs> यकाय गणदताय गन धीमहि गुणशरीराय गुणवंदताय गुणेशाना धीमहि गुणाधी कदंताय वक्रतुंडाय तोंडा गौरी तनियायम गजेशानाय बाचंद्राय श्री गणेशा धीमह हे कदंताय वक्रतुंडाय तोंडा गौरीतन धीमह गजेशानाय बालचंद्रा श्री गणेशा धीमह रे मबानी मने बामा रे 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 बाबा निबारे जाने रे बने बी जाबा बी जा रे जाने बामा निबा मारे मारे बामा निबारे मरे रे बी जाना चतुराय गानप्राणाय गानान्तरात्मने गाना गानोत्सुकाय गानमन्ताय गानोत्सुकमनसे गुरुपूजिताय गुरुदैवताय गुरुकुलस्थायि गुरुविक्रमाय गुहप्रवराय गुरवे गुणगुरवे गुरुदैत्यकरक्षेत्रे सारा गीत तत्य गीतोत्रय धीमह गूटकुलय गंधमताय गोजय बराय धीमह गुणादीताय गुणीय गुण प्रवेशा धीमह एक कदंताय वक्र तोंडा गौरी तनयाय धीमहि गजेशानाय भालचंद्राय श्री गणेशा धीमह जाता ओषधयो देवेभ्यस्तृयुगम् पुरा वन्दामि बभ्रूणामहगम् शतम् धामानि सप्त च शतम्बोऽम्बधामानि सहस्रमुतबोरुहः अथ शतक्रत्वो योजमिमम् मे अगदम् कृता पुष्पावदे प्रसोवदे स्फलिमेरफला उता अश्वा इव सजित्परेर्वेरुधः पारयिष्णवः ओषधेरिति मातरस्तद्दो देवेरुपब्रुवे प्रपागंसि विघ्नतेरितलपश्चातयमानाः अश्वत्थेवो निषदनम् पर्णेवो वसतिः कृता गोपा जगित्किला सथ यत्सनवथ पूरुषम् यदहम् वाजयम् निवा ओषधीर्हस्त आदधे आत्मा यक्ष्मस्य नश्यति पुराजीवगर्भो यथा यदौषधयः सङ्गच्छन्ते राजानः समिताविव विप्रस्त उच्यतेऽभिजग्रक्षोहामीपचातनः निष्कृतिर्नामपमाताथा योजग्रस्थसङ्कृते हि सराः पतत्रिणीष्टनयदामयति निष्कृता न्याव न्यान्यस्या उपावता ताः सर्वा विदाना स्तम्विधाना इदम् मे प्रावतावचः उच्छुष्मा ओषधीनाम् गावो गोष्ठादिवेरते धनगम् च निश्चन्ती नामात्मानम् तव पूरुष अतिविश्वाः न इव व्रजमक्रमुः ओषधजः प्रातित्यभुर्जित्यञ्च तनुवागुम् रपः यास्त आतस्थुरात्मानया आविविविशुः परः परुः तास्ते यक्ष्मम् निबाधन्तामुग्रो मध्यमशीदिव साकम् यक्ष्मप्रपतश्येन किटि देविना साकम् वा तस्य भ्राज्या साकम् नश्च निहाकजा अश्वावती गम् सोमवती मोर्जयन्ति मुदोजसम् आवित्सि सर्वा ओषधीरस्मा अरिष्टतातये याः फलिनीर्या अफला अपुष्पायाश्च पुष्पिणेः बृहस्पतिप्रसूतास्ता नो मुञ्चन्त बृहसहा या ओषधजस्तोपराज्ञेः प्रविष्टाः पृथिवी मनो तासाम् त्वमस्त्युत्तमा प्रणो जीवातवे सुवा अवपतम् तेरपदम् विव ओषधजः परी यन् जीवमश्नवामहै न सरि स्यातिपौरुषः याश्चेदमुपशृण्वन्तिश्च दूरम् परागताः इह सङ्गद्यता सर्वा अस्मै सम् मा वोरिषत्खनिता यस्मै चाहम् खनामि वः विपचतुष्पदस्माकगुम् सर्वमस्त्वनातुरम् ओषधजः सम्पदम् ते सोमेन सह राज्ञा यस्मैकरोति ब्राह्मणस्तगुम् संहर संहर मृत्योर्मोचय मोचय आयुर्वर्धय वर्धय क्षिप्रारोग्यम् च कुरु कुरु सर्वकार्यसिद्धिम् कुरु कुरु ॐ नमो भगवते महासुदर्शनाय दीत्रे ्वालापरिवृताय सर्वारिष्टविनाशाय सर्वसम्पत्कराय सर्वदिच्छोभणकराय सहस्रज्वालाय परमात्मने परब्रह्मणे परञ्ज्योतिषे हुम् फट् स्वाहा ॐ श्रीं ह्रीं ऐं कृष्णाय गोविन्दाय गोपीजनवल्लभाय पराय परमपुरुषाय परम गोविन्दाय गोपीजनवल्लभाय पराय परमपुरुषाय परमात्मने परमा परकर्म मन्त्रयन्त्रतन्त्रौषधास्त्रशस्त्राणि संहर संहर मृत्योर्मोचय मोचय आयुर्वर्धय वर्धय क्षिप्रारोग्यम् च कुरु कुरु सर्वकार्यसिद्धिम् कुरु कुरु ओम् नमो भगवते महासुदर्शनाय दीत्रे परिवृताय सर्वारिष्टविनाशाय सर्वसम्पत्कराय सर्वदिक्षोभणकराय सहस्रज्वालाय परमात्मने परब्रह्मणे परञ्ज्योतिषे बुम्भट् स्वाहा